विद्या ददाति विनयं विनयात्याति पात्रतां पात्रत्वात् धनमाप्नोति धनाधर्म ततः सुखम्। प्रणम्य शिरसा देवौ पितामह महेश्वरौ नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणाय जानवी जानवी अम्बा किं करोति? अहं भरतमुनि विरचिता नाट्यशास्त्रं पठन्ती अस्मि अम्बा। पठनं मास्तु किमपि मास्तु गृहे बहु कार्यमस्ति आगच्छतु उत्तिष्ठतु। जानवी कतिवारं वदामि आगच्छतु आगच्छतु। पात्ररक्षणं करोतु कतिवारं वदामि प्रतिदिनम् एवमेव करोति करोतु। अम्बा अहं नाट्यशास्त्रं पठित्वा नाट्याभ्यासं कृत्वा प्रमुखनाट्यकलाकारिणी उमामुरलीकृष्ण इव भवितुम् इच्छामि। कृपया अनुज्ञा ददातु अम्बा। अम्बा अम्बा आगच्छतु आगच्छतु आमुक्ता आगच्छतु। पात्राणि सन्ति शुभ्रं करोतु। माता अहं पठितुम् इच्छामि। माता पात्राणि सन्ति शुभ्रं करोतु। माता अहं सम्यक् शुभ्रं करोतु। अहं वैद्य भूत्वा रोगिणां कृते वैद्यसेवा करोमि। कृपया अनुज्ञा ददातु अम्बा। कृपया कृपया। वस्त्राणि सन्ति प्रक्षालयतु। वस्त्राणि सन्ति प्रक्षालयतु। माता वस्त्राणि सन्ति प्रक्षालयतु। माता कृपया प्रक्षालयतु। माता अहं पठितुम् इच्छामि। गत्वा माता प्रक्षालयतु। आमुक्ता गच्छतु। हस्तस्य भूषणं दानं सत्यं कंठस्य भूषणं श्रोत्रस्य भूषणं सर्वाणि किं करोति? अहं पठन्ती अस्मि अम्बा। पठनं वा? पठनं लेखनं बालिकानां कृते नास्ति। अत्र आगत्य गृहकार्यं करोतु शीघ्रम्। अम्बा बालिकाः अपि सर्वकार्याणि कर्तुं शक्यते अम्बा। अस्माकं राष्ट्रपति अपि महिला एव। ज्येष्ठः वदन्ति मनोमेधाशक्तिः महिला महिला अबला नास्ति सबला इति। अम्बा अम्बा अहमपि पठितुम् इच्छामि अम्बा। अस्तु उत्तमबालिका। प्रपञ्चीकरण अभवत् तथापि समाजे बालिकाः कानिचन वस्तूनि उपयोगं कर्तुं न जानन्ति। बालिकाः सम्यक् पठन्ति चेत् नाट्य संगीत रचक अन्तर्जालमाध्यमं द्वारा पाठनम् इत्यादि वृत्त्याः गृहे एव स्थित्वा नैपुण्यं धनं च सम्पादयितुं योग्याः भवितुम् अर्हन्ति। पठनेषु अति निगूढविषयाः अपि अपठं जनका इति प्रह्लादः उक्तवान् खलु। तदर्थं बालिकाः उन्नतविद्या सुविद्या अवश्यं पठनीयम्। उदाहरणार्थम् अद्यतनमहिला सुधामूर्ति भगिनी पूर्वकाले वेदाङ्गानि पठितवत्यः। मोल्ला विजयामाता झांसी लक्ष्मीबाई अहल्याबाई केल्कर् लक्ष्मीबाई केल्कर् इत्यादि महिलाः लघुबालिकातः उत्तमविद्या सुविद्या पठित्वा समाजे बहु उत्तमकार्यं कृतवत्यः। चलन् चलन् नवभारत बालिकाः ओ वीराङ्गनाः। यदि एका बालिका वा महिला वा पठन्ति चेत् सम्पूर्णपरिवारः सुशिक्षिता भवति। तद्वारा समाजम् अग्रे गच्छति। केचित् जनाः चिन्तयन्ति महिलाः पुरुषाः इव समानविद्या प्राप्नुवन्ति इति चिन्तयन्ति। परन्तु अग्रकुलाः धनाधिकाराः पट्टणेषु पठन्ति। परन्तु अस्माकं देशं ग्रामाधारितदेशं। तदर्थं सर्वाः महिलाः बालिकाः पठनीयमेव।